गुरुप्रार्थना। आबल्यात् किल सम्प्रदायविदुरे वैदेशिके ध्वन्यहं सम्भ्रम्याद्य विमूढधीः पुनरपि स्वाचारमार्गे रतः कृत्याकृत्यविवेकशून्यहृदयस्त्वत् पादमूलं श्रये श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु आत्मानं यदि चेन्न वेत्सि सुकृतप्राप्ते नरत्वे सति नूनं ते महति विनिष्टिरितिः ब्रूते श्रुतिः सत्यगीः आत्मावेदनमार्गबोधविदुरः कं वा शरण्यं भजे श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु कामक्रोधमदादिमूढहृदयाः प्रज्ञाविहीना अपि त्वत्पादाम्बुजसेवनेन मनुजा संसारपातोनिधिं तीत्वा यान्ति सुखेन सौख्यपदवीं ज्ञानैकसान्ध्यां यतः श्रीमन्लोकगुरो मदीयमानसः सौख्योपदेशं कुरु रत्यापङ्ककीटवत् भ्रमवशात् दुःखं सुखं जानतः कान्तापत्यमुखेक्षणेन कृतिनं चात्मानमाध्यायतः वैराग्यं किमुदेति शान्तमनसोऽप्यतुं सुदरं ततः श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु भार्यायाः परिरात्मजस्य जनको भ्रातुः समानोदरः पित्रोरस्मि तनुद्भवः प्रियसुह्यद्वन्द्वुः प्रभुर्वाण्यथा इत्येवं प्रभिभाव्य मोहजलदौ मज्जामि देहात्मदीः श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु सत्कर्माणि किमाचरेयमथवा किं देवताराधना मात्मानात्मविवेचनं किमु करोम्यात्मैकसंस्थां किमु इत्यालोचनसक्त एव जडदि कालं नयामि प्रभो श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु किं वा स्वाश्रितपोषणाय विविध क्लेशान् सहेयानिशं किं वा तैरभिकाञ्चितं प्रतिदिनं सम्पादयेयं धनं किं ग्रन्थन् परिशीलयेयमिति मे कालो वृथा याप्यते श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु संसाराम्बुधि वीचिभिर्बहुविधं सञ्चाररूयमानस्य मे माया कल्पितमेव सर्वमिति दीहि श्रुत्योपदिष्टामुः सद्युक्त्वा च दृढीकृतापि बहुशो नोदेति यस्मात् प्रभो श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु यज्ञानात् सुनिवर्तते भवसुखभ्रान्ति सुरूढाक्षणात् यद्यानात् किल दुःखजालमखिलं दूरी भवेदञ्जसा यल्लाभादपरं सुखं किमपि नो लब्धव्यमास्ते ततः श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु सत्यभ्रान्तिमनित्यदृश्यजगति प्रातीतिकेनात्मनि त्यक्त्वा सत्यचिदात्मके निजसुखे नन्दामि नित्यं यथा भूयः संसृतितापतत्पह्युहृदयो नस्यां यथा च प्रभो श्रीमन्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु।